ईपीजी पाठशालायां समेषाम् अत्र स्वागतं सुस्वागतं। मम नाम डॉक्टर विष्णुपद महापात्रो अस्ति। अहम् अत्र श्री लाल बहादुर राष्ट्रीय संस्कृत विद्यापीठे न्याय वैशेषिक विभागे सहायकाचार्य रूपेण कार्यरतो अस्मि। मदीय निर्धारित पाठ्यग्रंथ विद्यते न्याय सिद्धांत मुक्तावल्याः अनुमानखण्डः। तत्र अनुमानखण्डेषु आदौ अनुमितेः स्वरूपं, परामर्शस्य स्वरूपं, पूर्वपक्षव्याप्तेः स्वरूपं, सिद्धान्तव्याप्तेः स्वरूपम् इति विषयम् अधिकृत्य अस्माभिः अत्र पाठितः। सम्प्रति तु पक्षधर्मता अथवा पक्षता स्वरूपम् अधिकृत्य अद्य तु पाठयामः। तत्र अनुमितौ व्याप्तिज्ञानं करणं भवति, परामर्शश्च व्यापारो भवति। परामर्शस्य किं लक्षणमिति जिज्ञासायां मुक्तावलीकारैः विश्वनाथ पंचानन भट्टाचार्यैः परामर्शस्य लक्षणम् इत्थं कारिकामुखेन प्रतिपादितं। व्याप्यस्य पक्षवृत्तित्वदिः परामर्श उच्यते। अर्थात् व्याप्ति विशिष्ट पक्षधर्मता ज्ञानं परामर्श भवति। तज्जन्यं यद् ज्ञानं भवति तादृशं ज्ञानं च अनुमिति भवति इति नैयायिकानां राद्धान्तः। तत्र परामर्शलक्षण घटकीभूता या व्याप्ति सा व्याप्ति का इति जिज्ञासायाम् आदौ पूर्वपक्षरूपेण व्याप्ति साध्यवदन्यस्मिन् असंबंध उदारता इति कारिका माध्यमेन पूर्वपक्ष व्याप्ते स्वरूपम् अस्माभिः पूर्वं तु चर्चितम्। एवञ्च इदं वाच्यं ज्ञेयत्वात् इति केवलान्वयी साध्यक सद्धेतौ अव्याप्ते परिहारार्थं पूर्वपक्ष व्याप्ति लक्षणं परित्यज्य अथवा हेतुमन्निष्ठा विरहा प्रतियोगिना साध्येन हेतुरेकाधिकरण्यं व्याप्तिरुच्यते इति सिद्धांत व्याप्ति लक्षणम् अस्माभिः स्वीकृतम्। तत्र व्याप्तेः निरूपणं तु अस्माभिः कृतं, परन्तु अपरञ्च यो घटकीभूतः पदार्थः विद्यते पक्षधर्मता, तस्याः पक्षधर्मतायाः किं स्वरूपं तादृश स्वरूप जिज्ञासायाम् अद्य तु पक्षता स्वरूप विषये काचित् चर्चा अत्र उपस्थाप्यते। तत्र एवं भवति, पक्षधर्मत्वं वा पक्षता व्याप्ति विशिष्ट पक्षधर्मता ज्ञानं जो परामर्श विद्यते तस्य परामर्शस्य लक्षणे घटकीभूता या व्याप्ति तस्याः व्याप्तेः स्वरूपं पूर्वं तु अस्माभिः उपस्थापितम्। अद्य तु पक्षधर्मता विषये काचित् चर्चा अत्र उपस्थाप्यते। तत्र पक्षधर्मता का इति जिज्ञासायाम् आदौ मुक्तावलीकारैः कारिकामुखेन प्रतिपादितं सिसाधै शयाशून्य सिद्धिर्यत्र न विद्यते सपक्षस्तत्र वृत्तित्व ज्ञानादनुमितिर् भवेत्। अस्या कारिकाया व्याख्याना अवसरे अस्माभिः इदं ज्ञातव्यम्, अत्र पक्षता निरूपणे का संगति, पक्षधर्मता इति अनयोर्मध्ये को भेदः, एतत् सर्वं ज्ञात्वा तदनन्तरं तु अस्माभिः पक्षता स्वरूप विषये काचित् चर्चा कर्तुं शक्यते। एवञ्च तत्र पक्षधर्मतयोः को भेदः इति जिज्ञासायाम् उच्यते। आदौ तत्त्वचिन्तामणिकारैः गङ्गेशोपाध्यायैः इत्थं प्रतिज्ञातं पक्षता निरूपण प्रकरणे व्याप्त्यनन्तरं पक्षधर्मता निरूप्यते। आदौ तु पक्षधर्मताया एव प्रतिज्ञा कृता तैः, तदनन्तरं तु उक्तं तत्र न तावत् संदिग्धसाध्यधर्मत्वं पक्षत्वं, तर्हि पक्षत्वस्यैव लक्षणं कृतं, परन्तु पक्षधर्मता पक्षतयोः को भेदः इति जिज्ञासायाम् उच्यते। नास्ति अनयोः कोऽपि भेदः। कुत इति चेत् पक्षधर्मत्वं नाम पक्षवृत्तित्वमेव, नाम तत्र धर्मत्वम् आधेयत्वं, पक्षवृत्ति या आधेयता, तत्र आधेयता बति पक्षधर्मता एव भवति। अर्थात पक्षे धर्मत्वं यस्या सा पक्षधर्मता, सैव पक्षधर्मता एव पक्षता पदेन
व्यपदिष्टा भवति देवतादिवत् स्वार्थिकतल प्रत्ययात् भवत्येव इति आचार्याणां सिद्धांत। अतः पक्षधर्मता पक्षतयो मध्ये नास्ति कोऽपि भेदः। किमर्थमिति चेत् धर्मत्वं यदि आधेयत्वं भवति तर्हि आधेयता कुत्र अस्ति? पक्षे अस्ति। तर्हि आधेयता पक्षधर्मता पक्षवृत्तिता कुत्र गच्छति? पक्षे गच्छति। अतः पक्षवृत्तिता यत्र अस्ति कुत्र अस्ति? हेतौ अस्ति इति कृत्वा पक्षधर्मता पक्षतयो नास्ति कश्चन भेदः। एवञ्च व्युत्पत्त्यर्थं स्वीकृत्य यदि अस्माभिः स्वीक्रियते पक्षधर्मत्वं पक्षतयोः इति अनयो भेदो नास्ति चेत् तर्हि पक्षताया वा पक्षधर्मताया किं स्वरूपं तदेव वक्तव्यम् इति जिज्ञासायाम् आदौ तत्र पक्षतानिरूपणे संगतिरपि वक्तव्या। तत्र व्याप्तिनिरूपणान्तरं पक्षधर्मतानिरूपणे का संगति इति जिज्ञासायां तत्र दिधितिकारैः रघुनाथशिरोमणिपादैः उच्यते। अत्र अनुमितिलक्षणैक कार्यानुकूलत्व संगत्या व्याप्तिनिरूपणान्तरं पक्षधर्मता निरूपयितुम् आह व्याप्ति इति। अर्थात अनुकूलैक कार्यत्व संगत्या नाम एक कार्य कारित्व संगत्या व्याप्ति निरूपणान्तरं तु पक्षधर्मता निरूप्यते। एवञ्च यदि परामर्शानन्तरं तु पक्षताया निरूपणं क्रियते चेत् तर्हि तत्र एतादृशा संगति भवितुं नार्हति। यद्यपि व्याप्ति निरूपणान्तरं पक्षधर्मता निरूपणे एक कार्यकारित्व संगति संभवति तथापि परामर्श निरूपणानन्तरं पक्षता निरूपणे तु उपद्घात संगति भवति इति मुक्तावलिकाराणाम् आशय। अतः का नाम पक्षधर्मता इति तैः आदौ जिज्ञासा कृता। एतेन ज्ञायते पक्षधर्मत्वं कुत्र अस्ति? परामर्श लक्षण घटक भूत पदार्थ एव पक्षधर्मत्वं भवति। तस्या पक्षधर्मतायाः निरूपणे अर्थात परामर्श निरूपणान्तरं पक्षधर्मता निरूपणे तु उपद्घात संगतिरेव सूचिता भवति। अस्तु व्याप्त्यनन्तरं तु पक्षता निरूपणे तु भवति एककार्यकारित्व संगति, परामर्श निरूपणान्तरं तु पक्षता निरूपणे भवति उपद्घात संगति। यद्वा भवतु एतादृश्या संगत्या एव अस्माभिः पक्षताया निरूपणम् अत्र क्रियते। तत्र पक्षताया किं स्वरूपम् इति जिज्ञासायाम् अस्ति दार्शनिकानां महती विप्रतिपत्तिः। सिसादैसा मात्रं पक्षता इति प्रशस्तपादाचार्याः वदन्ति। सिसादैसा विरोधी प्रमाणाभावः पक्षता इति वैशेषिक सूत्रोपस्कारकाराः शंकरमिश्रपादाः प्रवदन्ति। सिसादैसा विरह सहकृत साधक प्रमाणाभावो यत्र अस्ति स पक्षः तद्वान् पक्षता इति। अर्थात सिसादैसा विरह सहकृत साधक प्रमाणाभावो पक्षता तद्वान् पक्ष इति तत्वचिंतामणिकाराः गंगेशोपाध्यायाः प्रवदन्ति। एवञ्च सिसादैसा विरह विशिष्ट स्वक्षणाभ्यवहितोत्तरक्षण इत्यादि लक्षणं तु तत्र क्षणप्रक्रिया माध्यमेन यद् लक्षणम् उपस्थापितं तादृशं लक्षणं तु सार्वभौमनैयायिकाः तत्र उपस्थापितं पक्षता निरूपण प्रसंगे। यद्वा भवतु सिसादैसाया पक्षतात्वं संभवति वा न वा, साध्य संशयस्य पक्षतात्वं संभवति न वा, अथवा सिसादैसा विरह सहकृत साधक प्रमाणाभावस्य पक्षतात्वं संभवति न वा इति पक्षत्रयं मनसि निधाय अत्र आदौ पक्षताया लक्षणम् अत्र उपस्थाप्यते। सिसादैसा मात्रं पक्षता भवति न वा। तत्र मुक्तावलिकारैः उच्यते सिसादैसा मात्रं न पक्षता। कुतः चेत् सिसादैसा नाम साधयितुम् इच्छा सिसादैसा, अर्थात पर्वते वन्यनिमितिर्मे जायताम् इत्याकारिका इच्छा यदि पक्षता स्यात् तर्हि यत्र वह्निव्याप्य धूमवान् पर्वत इति परामर्श जायते तदनन्तरं तु यदि पर्वतो वह्निमान् इत्याकारक साध्यवत्ता निश्चय अर्थात सिद्धि विद्यते तत्र सिद्धि समकाले पर्वते वन्यनुमितिर्मे जायताम् इति इच्छा जाते सति अनुमिति भवत्येव। अतः सिसादैसाया उत्तेजकत्वम् एवञ्च अनुमितौ सिद्धेः प्रतिबन्धकत्वं नैयायिकैः कल्प्यते। यदि च सिसादैसा मात्रस्य पक्षतात्वं स्वीक्रियते तर्हि गगनं मेघवत् घनगर्जनात् इत्यत्र किं भवति?
बिनापि सिसाधैसायाम अर्थात गगने मेघानुमितिर्मे जायताम इति इच्छाया अभावेपि तत्र घनगर्जनेन मेघानुमिते दर्शनात् सिसाधैसा मात्रं न पक्ष्यता इति मुक्तावलिकाराणाम् आशयः। यतो हि अहं प्रकोष्ठे अस्मि परन्तु घनगर्जनं तु श्रोत्रेन्द्रियेण तत्र श्रूयते, परन्तु तत्र गगने मेघानुमिति जायताम इति इच्छा नास्ति, तथापि तत्र घनगर्जनश्रवणेन मेघानुमितिर्भवति इति कृत्वा इच्छायाः सिसाधैसायाः पक्ष्यतात्वं नाङ्गीक्रियते। यदि सिसाधैसा मात्रस्य पक्ष्यतात्वं नाङ्गीक्रियते तर्हि साध्यसंशयस्य पक्ष्यतात्वं स्यात्, तदपि अस्माभिः वक्तुं न शक्यते। तत्रैव नाम गगनं मेघवद्घनगर्जनादि इत्यादि स्तरे विनापि साध्यसन्देहे नाम गगनं मेघवन्नवा इत्याकारक संशयम् अंतरापि गगनं मेघवत् इत्याकारक अनुमिते दर्शनात् साध्य संशयस्यापि पक्ष्यतात्वम् अस्माभिः नाङ्गीक्रियते। अतः सिसाधैसा मात्रमपि न पक्ष्यता, साध्य संदेहो वा न पक्ष्यता इति मुक्तावलिकारैः अभिहितं। तत्र केचन पक्ष्यतरमिश्राः सन्ति, ते प्रवदन्ति अनुमितिजनिका इच्छा एव पक्ष्यता स्यात्। यदि अनुमितिजनक इच्छा पक्ष्यतात्वं स्वीक्रियते तर्हि ईश्वरेच्छाया अपि नित्यत्वात्, इच्छाया सर्वदा ईश्वरे विद्यमानत्वात् तादृश इच्छाया अपि सततम् एव अनुमिति जायत, अतः अनुमितिजनिके इच्छाया अपि पक्ष्यतात्वं नाङ्गीक्रियते। अपितु सिसाधैसा विरह विशिष्ट सिद्ध्यभाव पक्ष्यता इति पक्ष्यतालक्षणं विश्वनाथ पंचानन भट्टाचार्यैः उरगीकृतम्। मन्ये इदमपि लक्षणं तत्र तत्त्वचिन्तामणिकाराणां गङ्गेशोपाध्यायानां यन्मतम् अस्ति तादृशमतानुसारिणमेव इदं लक्षणं सिसाधैसा विरह विशिष्ट सिद्ध्यभावः पक्ष्यता। तथैव कारिकावल्यामपि तैः उक्तं सिसाधैषया शून्य सिद्धिर्यत्र न विद्यते सपक्ष्यस्तत्र वृत्तित्व ज्ञानादनुमितिर्भवेदिति। तत्र किं भवति, अनुमितौ व्याप्तिज्ञानं करणं भवति, परामर्श व्यापारो भवति। नैयायिकानां मते तु लिंगदर्शनम् आदौ भवति, तदनन्तरं व्याप्तिस्मरणं, तदनन्तरं तु परामर्शः। तर्हि परामर्श अनन्तरं तु चतुर्थक्षणे तत्र अनुमिति भवति इति। परन्तु एका सिद्धि विद्यते, साध्यवत्ता निश्चयः। यदि पर्वते वह्निमत्ता निश्चय भवति चेत् तर्हि परामर्शादि सत्त्वेपि तत्र अनुमिति भवितुं नार्हति। यतो हि सिद्धेः अनुमितौ प्रतिबन्धकत्वात्। तत्र का नाम सिद्धिः जिज्ञासायां साध्यवत्ता निश्चयस्य सिद्धिरूपत्वं स्वीक्रियते उत वा साधकमानम् एव सिद्धि इत्यपि वक्तुं शक्यते। यतो हि तत्त्वचिन्तामणिकारे उक्तं साधकमानं साध्यवत्ता निश्चय। तर्हि साध्यवत्ता निश्चयस्य सिद्धिरूपत्वे यत्र प्रत्यक्षतः पर्वतो वह्निमान् वा पर्वते वह्नेः प्रत्यक्षं भवति तर्हि प्रत्यक्षसद्भावे अनुमिति भवितुं नार्हति इति कृत्वा तत्र पक्ष्यता सम्पादनाय सिसाधैषायाः कारणत्वम् अवश्यम् अङ्गीकर्तव्यम्। तर्हि सिसाधैषा तु उत्तेजिका भवति, सिद्धि प्रतिबन्धिका भवति कारणीभूताभाव प्रतियोगित्वात्। यतो हि प्रतिबन्धकस्य लक्षणं भवति कारणीभूताभाव प्रतियोगित्वं प्रतिबन्धकत्वं। प्रतिबन्धक समानकालीन कार्यजनकत्वमेव उत्तेजकत्वं भवति। यथा अस्माभिः उक्तं पूर्वं, यत्र इंधनादि संयुक्त वह्नि अस्ति तत्र दाहो भवति, परन्तु चंद्रकांतमणि सद्भावे तु दाहो न भवति। अतः चंद्रकांतमणेः प्रतिबन्धकत्वं कल्प्यते। चंद्रकांतमणि सत्त्वसत्सायां यदि सूर्यकांतमणेः सद्भावत्वम् आगच्छति चेत् तर्हि तत्र दाहो भवति। अतएव प्रतिबन्धक समानकालीन सूर्यकांतमणि सद्भावे कार्यस्य दाह कार्यस्य जननात् अतः सूर्यकांतमणेः यथा उत्तेजकत्वं स्वीक्रियते तथैव यत्र पर्वतो वह्निमान् इत्याकारक निश्चय विद्यते परामर्शसत्त्वसायां तत्र यदि सिसाधैषा न भवेत् तर्हि अनुमितिर्नैव भवति। अतः तत्र अनुमिति संपादनाय सिसाधैषाया उत्तेजकत्वं स्वीक्रियते। अर्थात प्रतिबंधक सिद्धि समानकालीन सिसाधैषा सत्त्वे कार्यस्य अनुमित्यात्मक कार्यस्य
जननात् अनुमितिं प्रति सिसाधैषाया उत्तेजकत्वं सिद्धेश्च प्रतिबंधकत्वं स्वीक्रियते। यदि सिसाधैषा विरह सहकृत साधक सिद्ध्यभावस्य पक्षतात्वं स्वीक्रियते तर्हि यत्र सिसाधैषा अस्ति सिद्धिरपि अस्ति तत्र तु परामर्शादि सद्भावे अनुमिति भवत्येव सिसाधैषाया उत्तेजकत्वं स्वीक्रियते। परंतु तत्र सिसाधैषा समान काले सिद्धि सत्वे कथम अनुमितिर्भवति इति जिज्ञासायाम् उच्यते। तत्र विशिष्टाभावोऽपि कल्पनीयः। अर्थात सिसाधैषा विरहत्वं सिद्धौ एव विशेषणीयम्। नाम सिसाधैषा विरह विशिष्टत्वं सिद्धौ विशेषणम् इति ग्रंथकाराणाम् अभिमतम्। यत्र तु सिद्धिरस्ति सिसाधैषापि अस्ति तत्र पक्षताया संपादनाय अनुमितेः उत्पादनाय च सिसाधैषा विरह विशिष्टत्वं सिद्धौ अवश्यं विशेषणीयम्। अत्र सिसाधैषा विरहत्वं नाम सिसाधैषा अभावः अत्र विशेषणं सिद्धिश्च विशेष्यं भवति। यत्र तु सिसाधैषापि अस्ति सिद्धिरस्ति तर्हि प्रतिबंधकस्य सिद्धे सद्भावत्वेपि विशेषणीभूतस्य सिसाधैषा विरहस्य तत्र अभावात् नाम विशेषणस्य अभावात् विशेषणाभाव प्रयुक्त विशिष्टाभाव कल्पनात् सिसाधैषा विरह विशिष्ट सिद्ध्यभाव तत्र संजात इति कृत्वा सिसाधैषा विरह विशिष्ट सिद्ध्यभावस्य पक्षतात्वम् अस्माभिः अंगीक्रियते। अर्थात् सिसाधैषा काले सिद्धि काले परामर्शादि सत्वे अनुमिति भवत्येव। एवंच तत्र क्षणप्रक्रियाम् उपस्थापयति विश्वनाथः। तत्र पूर्वपक्षिभिः इत्थम् आशंक्यते अस्तु यत्र परामर्श सत्वदशायां यदि सिद्धि अस्ति तर्हि सिसाधैषाया सद्भावे अनुमिति भवति। तादृशा अनुमितेः संपादनाय नैयायिकैः किं कृतं सिसाधैषा विरहत्वं सिद्धौ विशेषण रूपेण स्वीकृतम्। अर्थात सिद्धौ सिसाधैषा विरहत्वं विशेषितम्। अस्तु यत्र तु आदौ परामर्शः तदनन्तरं तु सिद्धि तदनन्तरं तु सिसाधैषा एवं क्रमेण जायन्ते। तत्र सिसाधैषा काले परामर्शस्य कारणस्य नाशात् अनुमिति नैव भवति। कुत इति चेत् अपेक्षा बुद्धिं परित्यज्य ज्ञानं प्रथमक्षणे उत्पन्नं भवति, द्वितीयक्षणे ज्ञानस्य स्थितिः, तृतीयक्षणे ज्ञानस्य ध्वंसो भवति। अतः द्विक्षणावस्थायित्वम् अपेक्षा बुद्धिम् अतिरिच्य समेषां ज्ञानानां भवति। अर्थात तृतीयक्षण ध्वंस प्रतियोगित्वमेव ज्ञानस्य भवति। तर्हि प्रथमक्षणे यदि परामर्शः द्वितीयक्षणे सिद्धि तर्हि तृतीयक्षणे या सिसाधैषा भवति सिसाधैषा काले परामर्शस्य नाशात् अनुमिति नैव भवति। एवंच यत्र प्रथमक्षणे सिद्धि द्वितीयक्षणे तु सिसाधैषा तृतीयक्षणे तु परामर्श काले सिद्धेः नाशात् प्रतिबंधकस्य विरहात् भवति अनुमिति। एवंच यत्र आदौ सिसाधैषा तदनन्तरं च सिद्धि तदनन्तरं च परामर्श तत्र परामर्शकाले उत्तेजिकायाः सिसाधैषाया नाशात् प्रतिबंधकभूतस्य सिद्धेश्च सत्वात् नानुमितिः। एवंच यत्र सिसाधैषा नास्ति सिद्धिश्च अस्ति तत्र प्रतिबंधकसद्भावात् परामर्शादि कारणसद्भावेपि अनुमिति न भवति। अतः भवद्भिः यद् सिसाधैषा विरहत्वं सिद्धौ विशेषितं
तन्न युक्तम जतो हि एकस्मिन् काले ज्ञानद्वयस्य अनुत्पन्नत्वात् जुगपद ज्ञानानुत्पत्ति मनसो लिंगम। मुक्तावलिकारे अपि उक्तम योग्य विभु विशेष गुणानां जोगपद्य अनिषेधात्। अर्थात सिसादैसा समकाले सिद्धि व सिद्धि समकाले सिसादैसा व परामर्श समकाले सिद्धि सिसादैसा वा इति भवितुं नारति इति सिसादैसा विरा विशिष्टत्वं सिद्धो विशेषणं व्यर्थम्। यत्र तु सिद्धि सिसादैसा क्रमेण भवन्ति तत्र परामर्शकाले तु एकस्य सत्त्वेपि अपरस्य असत्त्वे यदि सिसादैसाया उत्तेजिकाया विद्यमानत्वम् अस्ति तत्र अनुमिति भवत्येव। परन्तु यत्र सिसादैसा एव नास्ति तत्र सिद्धिसत्त्वदशायाम् अनुमिति कदापि भवितुं नार्हति। एवञ्च परामर्शस्य जनकत्वं भवति तर्हि परामर्शमन्तरा तु अनुमितिर्न भवति। अतः प्रथमक्षणे यदि परामर्शः स्वीक्रियते तर्हि तृतीयक्षणे नाम सिसादैसा वा सिद्धिकाले परामर्शस्य नाशात् अनुमिति भवितुं नार्हति इति कृत्वा एककालावच्छेदेन ज्ञानद्वयस्य स्थितित्वमेव नैव सम्भवति इति कृत्वा सिसादैसा विरह विशिष्टत्वं सिद्धौ विशेषणं व्यर्थम्। तन्मतमपि न युक्तमिति विश्वनाथः प्रवदन्ति। तेषाम् अयम् आशयः अस्तु ज्ञानानां तृतीयक्षणध्वंस प्रतियोगित्वम् अर्थात द्विक्षण अवस्थायित्वं भवतु नाम एकस्मिन् काले ज्ञानद्वयस्य अनुत्पद्यमानत्वे भी विशिष्ट ज्ञानस्य तु उत्पत्ति भवितुम् अर्हत्येव। अतः यत्र वह्निव्याप्य धूमवान् पर्वतो वह्निमान् इत्याकारक सिद्ध्यात्मक परामर्शः तस्य परामर्शस्य प्रत्यक्षं स्मरणं भा जायते तदुत्तर काले च सिसादैसा तत्र च पक्षता संपत्तये सिसादैसा विरह विशिष्टत्वम् अवश्यं सिद्धो विशेषणीयम्। एतेन किम् आयातम् मुक्तावलिकारे इत्थं प्रतिपादितं यत्र तु वह्निव्याप्य धूमवान् पर्वतो वह्निमान् इत्याकारक सिद्ध्यात्म परामर्शस्य प्रत्यक्षं स्मरणं वा तदनन्तरं च सिसादैसा तत्र अनुमिति संपत्तये सिसादैसा विरह विशिष्टत्वं सिद्धो अवश्यं विशेषणीयम्। अर्थात ज्ञानद्वयस्य एककालावच्छेदेन अनुत्पद्यमानत्वेपि विशिष्ट ज्ञानस्य उत्पत्तौ तु कापि हानि नास्ति। तर्हि एककाले तु विशिष्ट ज्ञानं जायते सिद्ध्यात्मक परामर्शः तस्य आकारो भवति वह्नि पर्वतो वह्निमान् धूमादित्यत्र वह्निव्याप्य धूमवान् पर्वतो वह्निमान् वह्निव्याप्य धूमवान् पर्वत परामर्शः भवति तस्मिन्नेव क्षणे पर्वतो वह्निमान् इति इन्द्रियसन्निकर्षो भी भवति। अतः प्रत्यक्षं भवति अयमेव वह्निव्याप्य धूमवान् पर्वतो वह्निमान् अयम् एव प्रकारः सिद्ध्यात्मक परामर्शः। तदनन्तरं च सिसादैसा भवति तत्र पक्षतात्व संपत्तये अस्माभिः सिसादैसा विरह विशिष्टत्वं सिद्धो विशेषणं दीयते। तथा विशेषणदाने किं भवति सिसादैसा विरह रूपस्य विशेषणस्य तत्र अभावात् सिसादैसाया सत्वात् सिसादैसा विरह विशिष्ट सिद्ध्यभावोपि जातः इति कृत्वा सिसादैसा विरह विशिष्ट सिद्ध्यभावो पक्षता इति पक्षतालक्षणं संगच्छते। तर्हि विशिष्टाभावः कतिविधः इति जिज्ञासायामुच्यते। विशिष्टाभावः त्रिविधः विशेषणाभाव प्रयुक्त विशिष्टाभावः विशेष्याभाव प्रयुक्त विशिष्टाभावः उभयाभाव प्रयुक्त विशिष्टाभावः। अर्थात यत्र सिसादैसा अस्ति सिद्धिरस्ति तत्र विशेषणाभाव प्रयुक्त विशिष्टाभावः जतो हि विशेषणभूतस्य सिसादैसा विरहस्य तत्र अभावात् विशेषणाभाव प्रयुक्त विशिष्टाभावः। यत्र च सिसादैसा नास्ति सिद्धिरपि नास्ति अर्थात यत्र सिसादैसायाः विरहत्वं विद्यते सिद्धेरपि विरहत्वं विद्यते तत्र तु विशेष्याभाव प्रयुक्त विशिष्टाभावः। कुतः इति चेत् सिसादैसा विरहो अस्ति अर्थात विशेषणम् अस्ति सिद्धि नास्ति अर्थात विशेष्यं नास्ति अतः विशेष्याभाव प्रयुक्त विशिष्टाभावो विद्यते। यत्र च सिसादैसा अस्ति
सिद्धिश्च नास्ति अत्र उभयाभाव प्रयुक्त विशिष्टाभाव। यतो सिसादशा अस्ति इति कथनेन सिसादशा विरहाख्य विशेषणं नास्ति, एवंच सिद्धि नास्ति इति कथनेन विशेष्यमपि नास्ति। अतः विशेषणमपि नास्ति विशेष्यमपि नास्ति, अतः उभयाभाव प्रयुक्त विशिष्टाभावः। अनेन प्रकारेण विशिष्टाभावत्रयं स्वीकृत्य सिसादशा विरह विशिष्टत्वं सिद्धौ विशेषितम्। एवंच पर्वतो वन्यमान धूमादित्यत्र यदि धूमलिंग का परामर्श अस्ति, पर्वतो वन्यमान इत्याकार का सिद्धिरपि अस्ति, परंतु आलोकेन वन्यमनुमीयाम इति इच्छा स्यात्, तादृश इच्छाया उत्तेजकत्वं नास्ति। यत्किंचित् ज्ञानं मे जायताम इति इच्छायापि उत्तेजकत्वं तत् नांगीक्रियते। अतएव यत्पक्षक यत्साध्यक यद्लिंगक अनुमिति भवति, सिद्धि सत्वदशायां तत्पक्षक तत्साध्यक तल्लिंग का अनुमिति विषयनी इच्छाया एवं उत्तेजकत्वम् अस्माभिः अंगीक्रियते इति विश्वनाथ पंचानन भट्टाचार्याणाम् आशयः। एतेन किं ज्ञातं? धूमलिंग का अनुमिति स्थले धूमलिंग का अनुमिति इच्छाया एवं उत्तेजकत्वम्, आलोकलिंग का अनुमिति स्थले तु आलोकलिंग के इच्छाया एवं उत्तेजकत्वम्, धूमलिंग का अनुमिति स्थले आलोकलिंग के इच्छाया उत्तेजकत्वं नास्ति। एवं च यत्किंचित् ज्ञानं मे जायताम इति इच्छायापि उत्तेजकत्वं नांगीक्रियते। अतएव कार्यतावच्छेदकुख्यौ कारणतावच्छेदकुख्यौ लिंगत्वमपि विशेषणीयम्। एवं च प्रत्यक्षातिरिक्तं ज्ञानं मे जायताम इति इच्छा सत्वे वन्यव्याप्य धूमवान् पर्वतो वन्यमान इत्याकार सिद्ध्यात्मक परामर्श सत्वे तु अनुमिति भवति। तत्र तु प्रत्यक्षातिरिक्तं ज्ञानं मे जायताम इति इच्छाया उत्तेजकत्वं स्वीक्रियते। तत्र एवं भवति अनुमितौ सिद्धे प्रतिबंधकत्वं भवति। अनुमितिरपि द्विविधा भवति। अवच्छेदकावच्छेदन अनुमिति भवति, अवच्छेदक सामानाधिकरण्येन अनुमिति भवति। तत्र अवच्छेदकावच्छेदनानुमितौ नाम परतत्वावच्छेदेन पर्वतसामान्यानुमितौ कस्या सिद्धेः प्रतिबंधकत्वम् इति जिज्ञासायामुच्यते मुक्तावलिकारे। अवच्छेदकावच्छेदेन अनुमितौ अवच्छेदकावच्छेदन सिद्धिरेव प्रतिबंधिका, अवच्छेदन सिद्धिरेव प्रतिबंधिका भवति। अवच्छेदक सामानाधिकरण्येन अनुमितिं प्रति तु सिद्धिमात्रस्य विरोधित्वम्। एतेन ज्ञायते यदि परतत्वावच्छेदेन सकल पर्वते यदि वन्ये अनुमिति क्रियते, तत्र परतत्वावच्छेदेन पर्वतो वन्यमान इत्याकारक सिद्धेरेव अवच्छेदकावच्छेदेन अनुमितौ प्रतिबंधकत्वं स्वीक्रियते। एकदेशावच्छेदेन अनुमितिं प्रति पर्वतैकदेशावच्छेदेन वन्य अनुमितिं प्रति पर्वतत्वावच्छेदेन साध्य सिद्धेः पर्वत एकदेशावच्छेदेन साध्य सिद्धिरपि प्रतिबंधकत्वं स्वीक्रियते। एतेन फलितं भवति अवच्छेदकावच्छेदेन अनुमितिं प्रति अवच्छेदकावच्छेदेन साध्य सिद्धेः प्रतिबंधकत्वम्, अवच्छेदक सामानाधिकरण्येन अनुमितिं प्रति अवच्छेदकावच्छेदेन अवच्छेदक सामानाधिकरण्येन च उभय सिद्धेः प्रतिबंधकत्वं स्वीक्रियते। अतएव उक्तं मुक्तावलिकारे अवच्छेदक सामानाधिकरण्येन अनुमितौ सिद्धिमात्रस्य विरोधित्वम्। अस्तु, अनुमितिं प्रति तु सिद्धे प्रतिबद्ध प्रतिबंधक भाव अस्माभिः अत्र प्रकल्पिता। सम्प्रति तु प्रत्यक्षं ज्ञानस्य कुत्र बलवत्वं कुत्र च न्यूनत्वम्, अर्थात प्रत्यक्षानुमित्योः प्रतिबंधक भावोपि वक्तव्यम्। तथा उच्यते समान विषयक यदि प्रत्यक्ष सामग्री अस्ति, समान विषयक यदि अनुमिति सामग्री अस्ति, तर्हि तत्र समान विषयक प्रत्यक्ष सामग्र्याः प्रतिबंधकत्वं स्वीक्रियते। यथा तु कार्यमात्रं प्रति कामिनी जिज्ञासायाः प्रतिबंधकत्वं स्वीक्रियते। यदि कामिनी जिज्ञासा भवति चेत् तर्हि किमपि कार्यं भवितुं नार्हति। अतः कामिनी जिज्ञासाय यथा स्वातन्त्र्येण प्रतिबंधकत्वम् अस्माभिः स्वीक्रियते, तथैव प्रत्यक्ष ज्ञान सामग्र्यापि प्रतिबंधकत्वं स्वीक्रियते। अर्थात समान विषय का प्रत्यक्ष सामग्री काले समान विषय का अनुमिति सामग्री सत्वदशायां समान विषय प्रत्यक्ष सामग्र्या एव उत्तेजकत्वं बलवत्वं प्रतिबंधकत्वं च कल्प्यते।
अर्थात समान विषय का अनुमिति सामग्री काले समान विषय का प्रत्यक्ष सामग्र्याया बलवत्वात् तत्र प्रत्यक्षमेव भवति। परंतु भिन्न विषय का अनुमिति सामग्री यत्र विद्यते भिन्न विषय का प्रत्यक्ष सामग्री अपि विद्यते तत्र भिन्न विषय का अनुमिति सामग्र्याः बलवत्वं कल्प्यते। अर्थात भिन्न विषय का प्रत्यक्ष सामग्री सत्वदशायां भिन्न विषय का अनुमिति सामग्री सत्वे भिन्न विषय का अनुमितिरेव भवति। अतः तत्र अनुमिति सामग्र्या एव उत्तेजकत्वं बलवत्वं च अस्माभिः कल्प्यते। अतएव अनेन क्रमेण सिसाधैसा विरह विशिष्ट सिद्ध्यभावः पक्ष्यता इति पक्ष्यतालक्षणम् आचार्यैः समर्थितम्। एतेन फलितं किं भवति? आदौ सिसाधैसा मात्रस्य पक्ष्यतात्वम् अस्माभिः निराकृतं। यतो हि यत्र सिसाधैसा नास्ति गगने मेघानुमितिर्मे जायतामिति इच्छा नास्ति तत्रापि गगनं मेघवत् इत्याकारक अनुमिति दर्शनात् सिसाधैसा मात्रस्य साध्य संशय मात्रस्य अनुमितिजनिक इच्छाया च पक्ष्यतात्वम् अस्माभिः निराकृतम्। एवञ्च यत्र सिसाधैसा अस्ति सिद्धिरपि अस्ति तत्र पक्ष्यतात्व संपादनाय सिसाधैसा विरह विशिष्टत्वं सिद्धौ विशेषितम्। एवञ्च यथा पूर्वपक्षवादिभिः प्रयुक्तम् एक कालावच्छेदन ज्ञानोद्देश्य उत्पत्ति भवितुं नार्हति तर्हि यत्र परामर्शः सिद्धि सिसाधैसा इत्थं क्रमेण भवन्ति तत्र सिसाधैसा काले परामर्शात्मकस्य कारणस्य नाशात् कथम् अनुमिति तत्र अनुमिति न भवति। एवञ्च यत्र सिद्धि सिसाधैसा परामर्श भवन्ति तत्र प्रतिबंधकस्य परामर्शकाले नाशात् अनुमिति भवति। एवञ्च यत्र सिसाधैसा सिद्धि परामर्शक्रमेण भवन्ति तत्र परामर्शकाले उत्तेजिकाया सिसाधैसा नाशात् अनुमिति न भवति। प्रतिबंधकस्य तत्र सद्भावात् तत्र अनुमिति कथं भवितुमर्हति? जुगपद ज्ञानानुत्पत्ति मनसो लिंगम भवति। अतः एक कालावच्छेदेन ज्ञानोद्देश्य उत्पत्ति भवितुं नार्हति। अतः तद्वारणाय सिसाधैसा विरह विशिष्टत्वं सिद्धौ विशेषणं निरर्थकं। तद्वारणाय अपि अयं प्रकल्पम इत्थं यत् प्रकल्पितम् आचार्यैः तत् प्रकल्पं परित्यज्य एतादृशमेकं ज्ञानं तैः संगृहीतं सिद्ध्यात्मक परामर्शः तस्य आकार भवति वह्निव्याप्य धूमवान् पर्वतो वह्निमान् इत्याकारक सिद्ध्यात्मक परामर्श तस्य परामर्श सत्वदशायां सिसाधैसा सत्वे अनुमिति संपादनाय पक्ष्यतात्व संपादनाय च सिसाधैसा विरह विशिष्टत्वं सिद्धो अवश्यं विशेषणीयम्। एवञ्च सिसाधैसा कुक्षौ लिंगस्यापि निवेशनं कर्तव्यम्। अन्यथा यत्किंचित् ज्ञानं मे जायताम् इत्यादि इच्छायाः धूमलिंगकानुमिति स्थले आलोकलिंग के इच्छायाः उत्तेजकत्वम् आगच्छति। तद्वारणाय लिंगस्यापि कारणतावच्छेद कुक्षौ नाम इच्छा कुक्षौ अवश्यं निवेशनीयं। तथा च तत्पक्षक तत्साध्यक तल्लिंगक अनुमिति विषयिनी इच्छाया एव उत्तेजकत्वं स्वीकरणीयम्। अनेन प्रकारेण सिसाधैसा विरह विशिष्ट सिद्ध भाव पक्ष्यता भवति इति नैयायिकानां सिद्धान्तः। एतदेव अत्र उपस्थाप्य अत्रैव उपरमामि। धन्यवादाः। नमो नमः।